शंकारूपेण मच्चित्तं पंकीकृतं भूद्यया किंकरीयस्य सामाया शंकराचार्यमाश्रये। भारती करुणापात्रं भारती पदभूषणं भारती पदमारूढ़ं भारती तीर्थमाश्रये। विद्याविनय संपन्नं वीतरागं विवेकिनं वंदे वेदांत तत्वज्ञं विधुशेखर भारतीं। दक्षिणाम्नाय श्रृंगेरी शारदापीठाधीश्वराणां जगद्गुरूणां श्री श्री भारती तीर्थ महास्वामिनां चरणकमलयोः साष्टांग प्रणामान् समर्प्य तत्करकमल संजातानां जगद्गुरूणां विधुशेखर भारती महास्वामिनां चरणकमलयोः सभक्ति श्रद्धं नत्वा भारतीय दर्शन अध्ययन अनुसंधान केंद्र द्वारा आयोजितायां अस्यां संगोष्ठ्याम् अद्य उद्घाटन समारोहं समारब्धुम् अस्याः सभायाः अध्यक्षान् अस्माकं परिसरस्य निदेशकान् आचार्यान् हंसधरछावर्यान् प्रार्थये। जानन्ति भवन्तः भारतीय दर्शन अध्ययन अनुसंधान केंद्र द्वारा अस्माकं राजीव गांधी परिसरे नैरन्तर्येण विविधानि शास्त्र संबद्धानि कार्याणि अनुसंधानानि च प्रचलन्ति इति। सद्यः गतमासे अस्माभिः एका साप्ताहिकी राष्ट्रीय कार्यशाला आयोजिता। यस्यां कार्यशालायां देशस्य विविधेभ्यः प्रान्तेभ्यः समागताः विद्वांसः एवं विविधिषवः छात्राश्च भागम् अगृह्णन्। सा कार्यशाला यशस्वितया संपन्ना। सम्प्रति पुनरेकवारं यथा केनोपनिषदः भाष्यस्य आरम्भे उच्यते, केनोपनिषदः शंकराचार्यैः भाष्यद्वयं लिखितं, पदभाष्यं वाक्यभाष्यं चेति। तत्र पदभाष्यं विलिख्यापि न तुतोष भगवान् भाष्यकारः इति अवतरणिकां कुर्वन्ति व्याख्यातारः। पुनरेकवारं तस्याः एव उपनिषदः भाष्यं रचयामासुः श्रीशंकर भगवत्पादाः। अतः तया रीत्या अस्माकं छात्राणामपि यथा छान्दोग्योपनिषदि भूय एव मा भगवान् विज्ञापयतु इति तथा परिप्रश्नः सेवा वर्तते अस्माकं छात्राणां। तस्मात् अस्माभिः इदानीं दर्शन अध्ययन अनुसंधान केंद्र द्वारा इयं कार्यशालायाः अनन्तरम् इयं संगोष्ठी आयोजिता वर्तते। अस्यां संगोष्ठ्याम् अद्य उद्घाटन समारोहे समुपस्थिताः सन्ति प्रथित यशसः आचार्याः विष्णुपद महापात्र महाभागाः एवं अन्ये च विद्वांसः समागताः सन्ति। सम्प्रति वयम् अस्य कार्यक्रमस्य वेदघोषपुरस्सरम् आरम्भं कुर्मः। अहम् आयुष्मन्तं श्रीवत्साङ्कं विज्ञापयामि। वेदघोषं कर्तुं वयं सर्वे उत्तिष्ठामः। हरिः ओम्। यदा आग्नेयो भवति आग्नेयो विब्राह्मणः अथ यत्सौम्यः सौम्यो हि ब्राह्मणः प्रसवायैव सावित्रः अथ यद्बार्हस्पत्यः एतद्वै ब्राह्मणस्य वाक्पतीयम् अथ यदग्निशोमीयः आग्नेयो विब्राह्मणः तौ यदा संगच्छेते अथ वीर्यावत्तरो भवति अथ यत्सारस्वतः एतद्धि प्रत्यक्षं ब्राह्मणस्य वाक्पतीयम् निर्वरुणत्वायैव वारुणः अथो य एव कश्च संसूयते स हि वारुणः अथ यद्या वा पृथिव्यः इंद्रो वृत्राय वज्रमुदयच्छत् तन्द्या वा पृथिवी नान्वमन्येताम् तमेतेनैव भागधेयेनान्वमन्येताम् वज्रस्य वा येषोऽनुमानाय अनुमतवज्रः सूयाता इति अष्टावेतानि हवीगुंषि भवन्ति अष्टाक्षरा गायत्री
గాయత్రీ బ్రహ్మవర్చసం గాయత్ర్యైవ బ్రహ్మవర్చసమవరుంధే హిరణ్యేన ఘృతముత్పునాతి తేజస ఏవ రుచే కృష్ణాజినేభిషించతి బ్రహ్మణో వా ఏతదృక్సామయో రూపం యత్కృష్ణాజినం బ్రహ్మణ్యేవైన మృక్సామయోరధ్యభిషించతి ఘృతేనాభిషించతి తథా వీర్యావత్తరో భవతి. హరి ఓం. शुभाशंसनानि श्रीवत्साङ्काय. सम्प्रति अस्माकं विश्वविद्यालयस्य कुलगीतस्य प्रसारणं भविष्यति. वयं सर्वे उत्तिष्ठामः. विराजते नवभास्करः सदा विराजते नवभास्करः विश्वविद्यालय संस्कृत विश्वविद्यालय प्राचीनबोधपरं परं संधारको बुधमण्डितो नवशोधबोधपरं परं परिपालयेति च पण्डितः वेदान्तवेदपुराणदर्शनसुधाकरः केन्द्रीय संस्कृत विश्वविद्यालय केन्द्रीय संस्कृत विश्वविद्यालय विविधाधुनिक संसाधनैः सुरम्यकले वधो नाना परिसरो भारते भरते प्रशस्त यशः यो चानस्तनो महानिति घोषपोषणतत्परः केन्द्रीय संस्कृत विश्वविद्यालय केन्द्रीय संस्कृत विश्वविद्यालय दृष्टिशक्ति समुचितो नवयोजना परियोजनो नवनीतिरीति समुन्नतो नवकल्पना रचनाचनः नवनोपलब्धिविभासितो गुरुवाविलासमनोहरः केन्द्रीय संस्कृत विश्वविद्यालय केन्द्रीय संस्कृत विश्वविद्यालय केन्द्रीय संस्कृत कुलगीतं प्रसारितवद्भ्यः रवीशवर्येभ्यः धन्यवादाः. इदानीं प्रज्वालितो ज्ञानमयः प्रदीपः इति उक्तिं स्मरन्तः वयम् अस्याः संगोष्ठ्याः उद्घाटनस्य ज्ञापनभूतं दीपप्रज्वलनं तत्र भागं गृह्णीमः. अहं परिसरनिदेशकान् एवमेव अद्यतनकार्यक्रमस्य अभ्यागतान् तथैव अस्याः संगोष्ठ्याः समन्वयकान् सर्वान् विदुषः सम्प्रार्थये दीपं प्रज्वाल्य अस्याः संगोष्ठ्याः उद्घाटनं विदधतु इति. अग्नेनय सुपथाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोध्यस्मज्जुहुरानमेनः भूयिष्ठान्ते नम उक्तिं विधेम प्रवः शुक्राय भानवे भरध्वम् हव्यं मतिञ्चाग्नये सुपूतं यो दैव्यानि मानुषा जनो गुंषि अंतर्विश्वानि विद्मना जिगाति. हरिः ओम्.
धन्यवादाः। सम्प्रति अस्यां संगोष्ठ्याम् उद्घाटकत्वेन एवं व्याख्यातृत्वेन च सुदूरात् दिल्लीनगरस्थ लाल बहादुर शास्त्री संस्कृत विश्वविद्यालयात् समागताः सन्ति अस्माकम् आचार्याः विष्णुपद महापात्र महाभागाः। तेभ्यः एवं अन्येभ्यश्च विद्वद्भ्यः स्वागतं व्याहरन्तु। तथैव अस्याः संगोष्ठ्याः प्रास्ताविकं वचः अपि उक्त्वा अस्मान् उद्बोधयन्तु इति अहं संगोष्ठ्याः समन्वयकान् न्यायविद्यायाः समन्वयकान् आचार्यान् नवीन होळ्ळ महोदयान् सम्प्रार्थये। विद्यासन्ध्योदयोद्रेकादविद्यारजनीक्षये यदुदेति नमस्तस्मै कस्मैचिद् विश्वतस्त्वजे। श्रीगुरुभ्यो नमः। परिसरेऽस्मिन् भारतीयदर्शन अध्ययन अनुसन्धानकेन्द्रं समारब्धमस्ति। तद्वारा कार्यक्रमाणां सञ्चालनमपि आरब्धमस्ति। एकः कार्यक्रमः समनुष्ठितः आसीत् साप्ताहिकी कार्यशाला इति। इदानीं द्वितीयः कार्यक्रमः एषः अस्ति। सः प्रथमकार्यक्रमः छात्राणां पूर्णतः उपयोगाय आयोजितः। इदानीं द्वितीयकार्यक्रमः एषः अस्ति विदुषाम् उपयोगाय। छात्राणाम् उपयोगः अस्ति एव, प्राधान्येन विदुषाम् उपयोगः भवतु इति आशयेन एषः द्वितीयः कार्यक्रमः आयोज्यमानः अस्ति, विद्वद्गोष्ठी इति। मानादीनां मेयसिद्धिः इति वयं सर्वे जानीमः। प्रमाणानां प्राधान्यं वर्तते शास्त्रेषु दर्शनेषु। तत्रापि प्रमाणेषु प्रत्यक्षस्य किञ्चित् असाधारणं स्थानं वर्तते। प्रमाणतो अर्थप्रतिपत्तौ प्रवृत्तिसामर्थ्यात् अर्थवत् प्रमाणम् इति न्यायभाष्ये प्रथमं वाक्यम्। सर्वेषामपि अस्माकं मनुष्याणां यत् लक्ष्यम् उद्दिष्टं वर्तते सुखप्राप्तिः दुःखनिवृत्तिः। मोक्षः इति पदेन अभिधीयमानः यः पदार्थः सोऽपि सुखप्राप्तिरूपो वा भवति दुःखनिवृत्तिरूपो वा भवति। तस्य परमपुरुषार्थस्य प्राप्तौ यः क्रमः अस्ति सः क्रमः अत्र भाष्यकारैः दर्शितः अस्ति। प्रमाणतो अर्थप्रतिपत्तौ प्रवृत्तिसामर्थ्यात् अर्थवत् प्रमाणम्। अस्यां प्रक्रियायां प्रथमं स्थानं भजते कः? प्रमाणमेव। प्रमाणतः भवेत् अर्थप्रतिपत्तिः। अर्थप्रतिपत्तिः इत्यनेन इष्टसाधनता ज्ञानं द्विष्टसाधनता ज्ञानम् अस्माभिः प्राप्तव्यम्। ज्ञानं ततः इच्छा ततः प्रवृत्तिः ततः चेष्टा ततः उपायप्राप्तिः फलप्राप्तिः इति क्रमः सर्वे जानन्ति। परन्तु प्रमाणतः अस्माभिः सम्पादनीयः भवति इष्टसाधनता निश्चयः अथवा द्विष्टसाधनता निश्चयः। ज्ञानानि बहूनि अस्माभिः सम्पाद्यन्ते, तत्र प्राधान्यं वर्तते कस्य? इष्टसाधनता ज्ञानस्य द्विष्टसाधनता ज्ञानस्य। इदं मम इष्टसाधनम् इदं मम द्विष्टसाधनं, नाम इदं हितसाधनम् इदम् अहितसाधनम् इति ज्ञानमेव प्राधान्यं भजते। तच्च ज्ञानं कस्मात् प्राप्तव्यमस्ति? प्रमाणात्। प्रमाणानि कति कानि इत्यत्रापि चर्चा महती वर्तते। तत्र न्याये तावत् प्रत्यक्षम् अनुमानम् उपमानं शब्दः इति अङ्गीक्रियते। इतोपि मीमांसायाम् अर्थापत्तिः अनुपलब्धिः इत्यपि अस्ति। चत्वारि प्रमाणानि तु इमानि प्रत्यक्षादीनि सन्त्येव। तत्र तावत् उपमानं तावत् सीमितविषयत्वात् अत्र न परिगणितम् इत्युक्तौ अग्रे वक्ष्यमाण चर्चायां भाष्यकारः तत् परित्यज्य कथयति अग्रे इयञ्च प्रमितिः प्रत्यक्षपरा। प्रमितिषु चतसृषु प्रत्यक्ष अनुमिति उपमिति शाब्दबोधेषु तत्र प्राधान्यात् तिसॄणां परिग्रहः यदि क्रियते तासुपि तिसृषु प्रमितिषु प्रत्यक्ष अनुमिति शाब्दबोधेषु प्रत्यक्षमस्ति खलु, सा प्रत्यक्षप्रमितिः परा। कुतः इति वार्तिककाराः कथयन्ति। प्रत्यक्षेण अधिगते अर्थे जिज्ञासा भावात्। भाष्यकारैः एव इतोपि स्पष्टीकृतं वर्तते।
सर्वेषामपि अस्माकं लोके कथं भवति प्रवृत्तिः जिज्ञासितमर्थम् आप्तोपदेशात् प्रतिपद्यते शब्दप्रमाणस्य आदौ विनियोगः आप्तोपदेशात् प्रतिपद्यते आप्तोपदेशात् प्रतीतं विषयं पश्चात् लिङ्गदर्शनेनापि बुभुत्सते इदानीम् अनुमानस्य विनियोगः लिङ्गदर्शनेन अनुमितं प्रत्यक्षतः दिदृक्षते प्रत्यक्षतः उपलब्धि अर्थे जिज्ञासा निवर्तते इत्थञ्च प्रत्यक्षप्रमितेः प्राधान्यं वर्तते प्राधान्यं नाम परत्वं वर्तते अन्तिमं स्थानं तस्यैव वर्तते उत्कृष्टं स्थानं तस्यैव वर्तते यतोहि प्रत्यक्षतः अर्थे प्राप्ते सति ततः परं जिज्ञासा नोदेति शान्ता भवति इति परन्तु प्रत्यक्षप्रमाणम् अपि अत्र परिगण्यते परम्परायां प्रत्यक्षप्रमाणस्य तावत् अत्र परम्परायां कुत्र स्थानम् इत्यत्र पुनः चर्चा वर्तते यतो अग्रे भाष्यकारः कथयन्ति प्रत्यक्ष अनुमानाभ्याम् ईक्षितस्य अन्वीक्षणम् अन्वीक्षा तया प्रवर्तते इति आन्वीक्षिके इति प्रत्यक्षतः ज्ञातस्य अर्थस्य पुनः परिशीलनं कर्तव्यम् इति कथयन्ति तञ्च प्रथमं प्रवर्तते प्रत्यक्षप्रमाणं प्रत्यक्षप्रमा अन्ते आगमिष्यति प्रत्यक्षप्रमाणम् आदौ आगमिष्यति कुतो हि प्रमाणं तावत् साधनविषयकं प्रमा तावत् साध्यविषयिणी इति इत्थञ्च प्रत्यक्षस्य प्राधान्यं वर्तते एव इत्यतः अस्माभिः अस्मिन् कार्यक्रमे विद्वद्गोष्ठ्यां प्रत्यक्षस्यैव चर्चा भवतु इति विचिन्त्य एषः विषयः अत्र निर्धारितः वर्तते अक्षस्य प्रतिविषयं वृत्तिः प्रत्यक्षं वृत्तिश्च सन्निकर्षः ज्ञानं वा इति प्रत्यक्षशब्देन प्रत्यक्षप्रमाणं प्रत्यक्षप्रमा एतदुभयमपि विवक्षितम् अतः प्रत्यक्षप्रमाणविषयेपि चर्चा भविष्यति प्रत्यक्षज्ञानस्य विषयेपि चर्चा भविष्यति तत्र सर्वेपि छात्राः जिज्ञासवः भागं ग्रहीष्यन्ति लाभान्विताः भविष्यन्ति इति अस्माकं दृढः विश्रम्भः अस्मिन् कार्यक्रमे अस्माकम् आह्वानम् अङ्गीकृत्य नवदेहलीस्थ श्री लाल बहादूर केन्द्रीय संस्कृत विश्वविद्यालयस्य नव्यन्याय विभागे आचार्यपदम् अलङ्कुर्वाणाः आचार्याः श्री विष्णुपद महापात्र वर्याः आगताः सन्ति तेभ्यः अस्मिन् अवसरे अस्माकं परिसरपक्षतः एतद् विद्वद्गोष्ठी पक्षतश्च हार्दं स्वागतं व्याहरामि परिसरस्य निदेशकान् अहं सम्प्रार्थये पुष्पगुच्छप्रदानेन एतेभ्यः स्वागतं द्योतयन्तु इति एवमेव सुदूरात् उज्जयिनी क्षेत्रात् समागताः सन्ति आचार्याः नैयायिकाः श्री सन्दीपवर्याः एतेभ्यः अपि हार्दं स्वागतं व्याहरामि एतेषां व्याख्यानम् अग्रिमसत्रेषु भविष्यति एवम् अस्माकमेव विश्वविद्यालये परिसरे अधिगतविद्यः डॉक्टर संदीप कानेटकर वर्यः अपि आदिचुञ्चनगिरी क्षेत्रात् आगतः अस्ति तस्मै अपि हार्दं स्वागतं व्याहरामि अस्माकं कार्यक्रमे सर्वत्र मार्गदर्शनं कुर्वन्ति अस्माकं परिसरस्य निदेशकाः आचार्याः हंसधर जावर्याः तेभ्यः अपि हार्दं स्वागतं व्याहरामि पुष्पगुच्छं प्रदाय स्वागतं व्याहरन्तु इति आचार्यान् गणेश ईश्वर भट्टवर्यान् अहं सम्प्रार्थये एवं विद्वद्गोष्ठ्यां बहवः विद्वांसः आगमिष्यन्ति बहवश्च छात्राः एतावत् आगताः इतोपि केचन आगमिष्यन्ति अध्यापकाश्च बहवः अत्र समुपस्थिताः सन्ति तत्र भवद्भ्यः सर्वेभ्योऽपि हार्दं स्वागतं व्याहृत्य विस्तरात् विरमामि स्वागतिकाः अभूवन्
नैयायिकधुरन्धराः आचार्याः नवीनहोळ्ळवर्याः प्रमाणपटवः नैयायिकाः। यद्यपि संगोष्ठ्याः विषयः वर्तते प्रत्यक्षप्रमाणविमर्शः, तथापि नैयायिकानां तथा प्रत्यक्षप्रमाणे प्रीतिः न भवति यथा अनुमानप्रमाणे। प्रत्यक्षेण परिकल्पितमप्यर्थम् अनुमानेन बुभुत्सन्ते तर्करसिकाः। तथापि अनुमानप्रमाणं प्रत्यक्षपूर्वकं प्रवर्तते। एवम् अस्माकं दर्शनेषु क्रमः अनुमानेन प्रमाणान्तरेण वा अर्थं सम्यक् विमृश्य अनन्तरं वाक्यशास्त्रेण मीमांसाशास्त्रीयसरणिम् अनुसृत्य वेदान्तवाक्यार्थं विचार्य वेदान्तानां यत् प्रमेयं किं तत् प्रमेयम् अप्रमेयं ब्रह्मैव वेदान्तानां प्रमेयं तत् अप्रमेयं ब्रह्म अस्माभिः ज्ञातुं प्रयतनीयम्। एवञ्च एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत इति सर्वोऽपि जनः कृतकृत्यो भविष्यति इति अस्माकं प्राचीनानाम् आचार्याणाम् आशयः। एवम् एतत् सर्वं मनसि निधाय इयं संगोष्ठी आयोजिता। तस्याः संगोष्ठ्याः प्रास्ताविकं वचः उक्तवन्तः अस्माकं नवीनहोळ्ळ महोदयाः। तेभ्यः अपि अहं स्वागतं व्याहरामि। मीमांसा प्राध्यापकान् आचार्यान् वेङ्कटेश ताताचार्यवर्यान् प्रार्थये तेभ्यः पुष्पगुच्छं प्रददतु, स्वागतञ्च द्योतयन्तु इति। धन्यवादाः आचार्येभ्यः वेङ्कटेशताताचार्यवर्येभ्यः। सम्प्रति प्रतीक्षितः समयः आगतः अस्ति। यथा अस्माकं दर्शन अध्ययन अनुसन्धानकेन्द्रस्य कार्यक्रमद्वयं तथैव अस्माकं भाग्यं विदुषां विष्णुपदमहापात्रमहाभागानां व्याख्यानद्वयं भविष्यति। अग्रिमसत्रे विस्तरेण ते न्यायशास्त्रे व्याख्यानं विधास्यन्ति। सम्प्रति अस्मान् उद्दिश्य उद्घाटनभाषणं विदधतु इति तान् अहं सम्प्रार्थये। मन्नाथ श्री जगन्नाथः मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। मुखं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। विद्यासन्ध्यदयोद्रेकाद् विद्यारजनीक्षये जदुदेति नमस्तस्मै कस्मैश्चित् विशतस्तुषे। सर्वादौ शारदा अम्बां प्रणम्य पुनश्च तत्र जे अधिष्ठिताः शंकराचार्याः आचार्याः भारतीतीर्थमहोदयाः तेषां चरणाजुगलौ प्रणमाञ्जलिं निवेद्य केन्द्रीय संस्कृत विश्वविद्यालयस्य राजीव गांधी परिसरे भारतीय दर्शनाध्ययन अनुसंधान केन्द्रस्य आनुकूल्येन आयोज्यमानायां संगोष्ठ्यां दर्शनेषु प्रत्यक्ष प्रमाण विषयम् उदरीकृत्य त्रिदिवसीया संगोष्ठी अत्र प्रचालिता अस्ति। अस्य उद्घाटन सत्रस्य जे आध्यक्ष्यं निर्वहन्ति अस्माकं नेत्रभूताः ज्योतिषशास्त्रे पारंगताः विद्वांसः आचार्याः, अस्य परिसरस्य निदेशकाः झा महोदयाः, पुनश्च अस्य कार्यक्रमस्य जे समन्वयकाः न केवलम् आन्वीक्षिकविद्यायामेव पाठवः अपितु वेदान्तेषुपि तेषां तादृशी गतिरस्ति। यतोहि न्यायशास्त्रम् अनधीत्य यदि वेदान्तशास्त्रम् अधीयते तर्हि अन्यायी वेदान्ती इति अस्माभिः स्वीक्रियते। अत एव न्यायशास्त्रस्य काणदं पाणिनीयं च सर्वशास्त्रोपकारकम् इति रीत्या तु तत्रैव ये पारंगता विद्वांसः न्यायविभागस्य विभागप्रमुखाः आचार्याः हुल्ला महोदयाः एवञ्च प्रत्यक्षेन तु ईश्वरस्य स्वीकृतिः अस्माकं शास्त्रे नास्ति, परन्तु अनुमानेनैव ईश्वरस्य ज्ञानं भवति, अर्थात् ईश्वरसाधकः अनुमानमेव भवति। एतादृश अद्वैत यतो नैयायिकानामपि अद्वैते तत्त्वेव गतिः अन्ततो गत्वा भवति। अत एव अस्य कार्यक्रमस्य सञ्चालकाः
तादृश ईश्वरसदृशः अद्वैतवेदान्तनिष्णाताः भट्टमहोदयाः, पुनश्च तत्र न्यायविभागीय आचार्यः श्यामसुन्दरमहोदयः, पुनश्च राघवेन्द्रमहोदयः, शशाङ्कमहोदयः, एवञ्च मीमांसाविभागस्य आचार्यः मन्ये प्रमुखः इति आचार्यः अस्माकं गुरुपरम्परातः, यतोहि NS कन्नन महोदय मदीय गुरवः आसन् पुर्यामेव, तेषां भातृवर्या ज्येष्ठ भातृवर्या श्रीनिवासन गुरवः आसन् वाराणस्यामेव मीमांसाशास्त्रे, तेषामेव सुपुत्र इति मन्ये वेङ्कटताताचार्यमहोदयः, एवञ्च उज्जयिन्तः सम्प्राप्ता अस्माकं मित्रमणयः सन्दीपकुमारमहोदयः, एवञ्च तत्र अन्येपि अत्र तत्त्वशास्त्रेषु अधीयाना विद्वांसः आचार्याः छात्राः स्निग्धा छात्राश्च सर्वान् अभिवन्द्य प्रणम्य च आचार्यै मत्कृते एकं गुरुदायित्वं दत्तम् इति उद्घाटकरूपेण, तथा सामर्थ्यम् अस्ति वा नास्ति इति अहं न जाने, तथापि आचार्याणाम् अनुकम्पया एव यत् प्राप्तं तदेव वक्तव्यं। न्यायशास्त्रे तु यद्यपि न्यायशास्त्रस्य छात्रो अस्मि, तथापि प्रमाण इति सूत्र प्रथमसूत्रे एव प्रमाणस्य प्रथमः उल्लेखः। तत्रापि आशंका जायते प्रमाणस्य मंगलार्थकत्वम् अस्ति न वा, तत्रापि वृत्तिकारैः तत्र मंगलार्थत्वं साधितं, यतोहि विष्णुसहस्रनामस्तोत्रे प्राप्यते प्रमाणं प्राणिलय इति पद्येन, तथैव तत्रापि प्रमाणस्य मंगलार्थकत्वेपि पुनः प्रमाणस्य मानाधीना मेय सिद्धि इति न्यायेन प्रमाणस्यापि तत्र प्राधान्यं, परन्तु प्रमाणस्य लक्षणम् अनुक्त्वा एव प्रमाणस्य विभागः आचार्य आदौ प्रदर्शित इति तत्र जिज्ञासा उदेति। यतोहि प्रत्यक्षानुमान शब्दः प्रमाणानि इति सूत्रकारैः यदुक्तं तत्र लक्षणं नैव निर्दिष्टं, पुनश्च तत्र विभाग चातुर्विध्यमिति कथं ज्ञातुं शक्यते। तदर्थं जयन्तभट्टाचार्यै तत्र न्यायमञ्जरी ग्रन्थे उक्तम्, एकेनानेन सूत्रेण द्वयं चाह महामुनि प्रमाणेषु चतुर्सङ्ख्यं तथा सामान्य लक्षणम्। तद्रीत्या तत्र ज्ञातुं शक्यते, अर्थात् व्युत्पत्तिवैचित्र्येण प्रमीयते इति प्रमाणं प्रमापरकम्, एवञ्च प्रमीयते अनेन इति प्रमाणमिति प्रमासाधनं प्रमाणमिति वक्तुं शक्यते। तर्हि प्रमाकरणं प्रमाणमिति यद् उच्यते तत्र नैयायिकानां विप्रतिपत्तिः नास्ति वा दार्शनिकानामपि विप्रतिपत्तिः नास्ति, बौद्धैरपि तथा योगबलादेव तस्य लक्षणं तथा स्वीक्रियते। एवञ्च तत्र न्यायसार ग्रंथेपि सम्यक् अनुभव साधनं प्रमाणमिति प्रमाणलक्षणं तु भासर्वज्ञैरपि तत्र प्रस्तुतं। तर्हि अनेन रूपेण तु प्रमाणलक्षणम् एवञ्च शब्दशक्ति सामर्थ्यात् तत्र चातुर्विध्यमपि ज्ञातुं शक्यते। अनेन क्रमेण तु नैयायिकानां मते तु प्रमाणचतुष्टयं, यथा आचार्यै प्रमाणतो अर्थप्रतिपत्तोपवृत्ति सामर्थ्यादिति सूत्रमुक्तं, तत्रापि आचार्याणाम् अग्रे गत्वा तत्र प्रामाण्यवादस्य प्रमाणवृत्तिधर्म प्रामाण्यं कथम् अस्ति तदपि तत्र परिष्कृतं विद्यते शास्त्रेषु। एवञ्च तत्र स्वतो वा भवति परतो वा भवति, अत्र तु नैयायिकानां मीमांसकानां तु विप्रतिपत्तिः अस्ति एव। तत्र परता प्रामाण्यं तु नैयायिकानां, स्वतः प्रामाण्यं तु मीमांसकानां। पुनश्च तत्र जैनानां मते तु प्रामाण्यम् अप्रामाण्यम् उभयोपि स्वतः इति तेषाम् आशयः भवति। यद्वा भवतु, परन्तु तत्र प्रमाणस्य संख्याविषये तु दार्शनिकानां महती विप्रतिपत्तिः दृश्यते। प्रत्यक्षम् एकमेव प्रमाणमिति चार्वाकाः वदन्ति, परोक्षम् अपरोक्षमिति प्रमाणद्वयमिति तत्र बौद्धानां भवति। तत्र बौद्धानां मते तु तत्र स्वलक्षणं सामान्यलक्षणमिति उच्यते। तत्र प्रत्यक्षमपि चतुर्विधं भवति, तत्र इन्द्रियज्ञानम् एवं मानसं योगज्ञानं, पुनश्च तत्र अस्ति तु संवेदनं स्वसंवेदनमिति तेषाम् आशये विद्यते। एवञ्च जैनानां मतेपि प्रत्यक्षं परोक्षमिति, यतोहि तत्र सूत्रमस्ति प्रत्यक्षं तदितरत् इति सूत्रमस्ति परीक्षामुखसूत्रे। तर्हि तत्रापि प्रमाणद्वयम् अस्माभिः स्वीक्रियते। वैशेषिकानां मतेपि प्रमाणद्वयं भवति, परन्तु तत्र शब्दोपमानैर्तु अनुमानैव अन्तर्गतत्वम् अस्माभिः स्वीक्रियते। यतोहि तत्र तु शब्दोपमानैर्नैव पृथक् प्रामाण्यं विश्यते, अनुमानगतार्थत्वादिति वैशेषिकं मतमिति वैशेषिकानां सरणे विद्यते। तस्य विचारोपि विद्यते, यतोहि तत्र निरवच्छिन्न विशेषता का शाब्दबोध न भवति, शाब्दबोध भवति, परन्तु निरवच्छिन्न विशेषता का अनुमिति न भवति घटादन्य इत्यादि स्थलेषु। एवञ्च तत्र तु
शाब्दबोधन अनन्तरं तु शाब्दयामिति तत्र अनुव्यवसायः भवति। अनुव्यवसायदृष्ट्या अपि तस्य सामर्थ्यम् अस्ति इति नैयायिकाः तत्र ब्रुवन्ति। तर्हि शब्दस्यापि पृथक् प्रमाणत्वं नैयायिकैः स्वीक्रियते। साङ्ख्यानां मते तु प्रमाणत्रैविध्यं, साङ्ख्ययोगानाम् उभयेषां मते तु तत्र भवति प्रत्यक्ष अनुमान आगमेति। वेदान्त प्राभाकरमीमांसानां मते तु तत्र अर्थापत्तिम् आहत्य एव पञ्चविधं तत्र प्रमाणम् एवञ्च अनुपलब्धिम् आहत्य तु षड्विधं प्रमाणमिति तेषां शरण्ये विद्यते। परन्तु सर्वेषु प्रमाणेषु तत्र प्रत्यक्षप्रमाणस्यैव तत्र सर्वोपजीवकत्वम् अस्माभिः उपजीव्यत्वम् अस्माभिः स्वीक्रियते। यतोहि प्रत्यक्षं विना तु अनुमानमपि भवितुं नार्हति। तत्रापि तत्पूर्वकम् अनुमानमिति यदुक्तं प्रत्यक्षपूर्वकम् अनुमानं भवति इति तेषाम् आशयः भवति। तर्हि यद्यपि आचार्ययुक्तं प्रत्यक्षपरिकल्पितमप्यर्थम् अनुमानेन बुभुत्सन्ते तर्करसिका, तर्हि प्रत्यक्ष आदौ तु प्रत्यक्षं तदनन्तरं तु हेतुप्रत्यक्षं विना तु तत्र लिङ्गिना बन्धिना तत्र ज्ञानं भवितुं नार्हति। तर्हि धूमस्य आदौ प्रत्यक्षं तत्र अपेक्षते, अत एव प्रत्यक्षस्यैव प्राधान्यम् अस्ति। एवञ्च प्रतिबद्ध प्रतिबन्धकभावदृष्ट्यापि तत्र प्रत्यक्षस्य प्राधान्यम् अस्माभिः स्वीक्रियते। समानविषय प्रत्यक्षसामग्री समानविषय अनुक्तिसामग्री अस्ति चेत् तर्हि प्रत्यक्षसामग्री बलवती भवति इति। एवञ्च शब्दादिक्षेत्रेपि शाब्दबोधादिक्षेत्रेपि तथा अस्माभिः अवलोक्यते। तर्हि प्रतिबद्ध प्रतिबन्धकदृष्ट्यापि शाब्दबोधसामग्र्या एव बलवत्वम् अस्माभिः स्वीकृत्य तत्र प्रत्यक्षस्यैव आदौ निर्वचनं क्रियते। तर्हि तत्र प्रत्यक्षविषये तु लक्षणं तु भिन्नं भिन्नम् अस्माभिः अभ्युपेयते। तत्र दर्शनान्तरेषु लक्षणं भिन्नं भिन्नम् अस्ति। अशेषं प्रत्यक्षमिति तु जैनानां दृष्टि भवति तत्र। तर्हि अशेषशब्देन तत्र स्पष्टमिति तत्र टीकाकारे तत्र उच्यते। अशेषं नाम स्पष्टं, तदपि प्रत्यक्षम् अनुमानेन एव व्यतिरेकानुमानेन एव साधयितुं शक्यते। नैयायिकानां मते अपि तथा अस्ति। प्रत्यक्षम् अनुमानमिति सूत्र परीक्षा प्रकरणे तत्रापि प्रत्यक्षस्य अनुमानद्वारा एव साधयितुमपि शक्यते। यदा तु आचार्ययुक्तं प्रत्यक्षपरिकल्पितमप्यर्थम् अनुमानेन बुभुत्सन्ते तत्र अनुमानमाध्यमेनापि प्रत्यक्षस्य सत्तां साधयितुम् अस्माभिः स्वीक्रियते। तर्हि तादृशस्य प्रत्यक्षस्य कीदृशं स्वरूपम् एवञ्च तत्र दर्शनान्तरेषु कीदृशं चिन्तनं विद्यते, तद्रीत्या एव दिनत्रयव्यापिनी इयं सङ्गोष्ठी प्रचलिष्यति। तत्र विदुषामेव तत्र आचार्याणां तत्र तु वाग्व्यवहारः भवति, येन तत्त्वज्ञानं भवति। तत्त्वज्ञानेन तु मोक्षस्यैव लक्ष्यं यत् पुरुषार्थः भवति तदपि प्राप्तुं शक्यते। तर्हि मोक्ष साक्षात् तु न भवति, परन्तु तत्र तत्त्वज्ञानेन मिथ्यादिज्ञानानां तु निवृत्तिर्भवति। ततो साक्षात् तु तत्त्वज्ञानेन मुक्तिर्न भवति। दुःखजन्म प्रवृत्तिदोषमिथ्याज्ञानानाम् उत्तरोत्तरापाय तदनन्तरापाय अपवर्ग इति शास्त्रकारे यत् सूचितं तदेव तद्रीत्या एव तस्य तेन लाभो भविष्यति। एवञ्च तत्र पाश्चात्यानाम् इन्द्रियानुभववादे बुद्धिवादे कीदृशी गतिः अस्ति तद्विषयकमपि चिन्तनमत्र भविष्यति इति मन्ये। एतदेव अत्र उपस्थाप्य अयं कार्यक्रमः सर्वदा सफलो भवतु इति जगदम्बां प्रणम्य अत्र ये आचार्याः सन्ति सर्वान् प्रणम्य अत्रैव उपरमामि। धन्यवादः। नमो नमः। धन्यवादाः आचार्याः। वस्तुगत्या आचार्यान् विष्णुपदमहापात्रमहाभागान् दृष्ट्वा एते नैयायिकाः इति दर्शनेन न ज्ञायते। यतः नैयायिकाः तादृशाः भवन्ति निग्रहस्थानशूराः, प्रमाणपटवः अन्येषां निग्रहे तथा समर्थाः भवन्ति। किन्तु विष्णुपदमहापात्रमहाभागानां दर्शनेन न तेषां व्याख्यानेन तेषां वैदुष्यस्य औन्नत्यं कियद्वर्तते इति अस्माभिः ज्ञातुं शक्यते। अग्रे च व्याख्यानं भविष्यति। ते च सुदूरात् समागताः सन्ति, श्रान्ताः सन्ति, तथापि शान्ता एव सन्ति। शान्ताः विशुद्धस्वान्ताः सहृदयाः। उच्यते खलु स एव सर्वशास्त्रज्ञः यस्य शान्तं सदा मनः। तादृशाः विद्वांसाः अस्माकम् अद्य उपलब्धाः सन्ति। तेभ्यः पुनरेकवारं धन्यवादान् विज्ञापयामि। सम्प्रति अध्यक्षभाषणम् अस्माकं परिसरस्य निदेशकाः आचार्याः हंसधर झावर्याः। इदानीं तु अत्र शास्त्रगोष्ठी प्रचलिष्यति। अस्माकं तु तत्तद्दिने कश्चन कार्यक्रमः विशेषः भवति, न सर्वेषु दिनेषु, किन्तु यथा न्यायशास्त्रे उच्यते साधारणकारणमिति। अस्माकं निदेशकानां कृते नित्योत्सवः। नित्योत्सवः नाम नित्यमेव शास्त्रोत्सवः। गतदिने एव साहित्यगोष्ठी सम्पन्ना।
अनन्तरं किञ्चित् दिनेभ्यः पूर्वं व्याकरणगोष्ठी सम्पन्ना, अग्रे शिक्षाशास्त्रे गोष्ठी भविष्यति इति श्रुतम्। एवम् अद्य तु एवं तेषु शास्त्रेषु गोष्ठी, एवञ्च सर्वेषु कार्येषु तेषां कारणत्वं वर्तते, तथा ते कार्यक्रमं निर्वर्तयन्तः मार्गदर्शनं च कुर्वन्तः सन्ति। तान् अहम् अभ्यर्थये अध्यक्षभाषणं वितन्वन्तु इति। ॐ यं शैवासमुपासते शिवेते ब्रह्मीति वेदान्तिनो बौद्धा बोधेते प्रमाणपटवः कर्तेति नैयायिकाः अर्हन्नित्यथ जैन शासनरता कर्मेति मीमांसका सोऽयं वो विदधातु वाञ्छितफलं त्रैलोक्यनाथो हरिः शारदा शारदां भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात् सदा शिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रीराम जय राम जय जय राम, श्रीराम जय राम जय जय राम, श्रीराम जय राम जय जय राम। मान्याः अद्यतन कार्यक्रमस्य मुख्यभूताः मुख्यातिथयः उद्घाटकाः न्यायादिशास्त्रेषु प्रथितयशस्काः आचार्यप्रवराः दूरदेशात् समागताः, तत्र उत्कलतः समागताः, देहलीतः समागताः श्रीमन्तः विष्णुपद महापात्र महोदयाः, तथैव अस्माकं पुरतः समागताः अस्माकं प्रार्थनाम् अङ्गीकृत्य उज्जयिनीतः समागताः आचार्याः सन्दीप शर्मा महोदयाः, पुनश्च सन्दीप कानिटकर वर्याः, एवं च अस्माकं कार्यक्रमस्य मुख्यभूताः तपोमूर्तयः शास्त्रमूर्तयः न्यायविभागस्य समन्वयकाः आचार्याः नवीन होल्लवर्य महोदयाः, पुनश्च सभायां विराजमानाः अस्माकं सम्मान्याः समेपि विद्वांसः प्रेयांसः छात्राः छात्र्यश्च। अत्यन्तं सुअवसरोऽयं यत् भारतीय दर्शनानुसंधान केंद्र द्वारा संचाल्यमाना दिनत्रय व्यापिनी विद्वद्गोष्ठी इदानीं द्वितीय चरणे प्रवृत्ता अस्ति। नूनमेव भवतां समेषाम् अस्माकं प्रियछात्राणां छात्रीणां सौभाग्यमस्ति, पूर्णफलमस्ति। प्रथमं तु पूर्णफलं यत् भवन्तः समेपि दैवीं विद्यां पठन्तः सन्ति। दर्शनशास्त्रं साक्षात् पूर्णमयशास्त्रं विद्यते, नात्र सन्देहः। तच्छास्त्रमनुसृत्य नैके विद्वांसः पूर्णपुरुषाः आगच्छन्ति भवतां कृते उद्बोधनार्थम्। अतः भवतां पूर्णफलम् एतत्, अस्माकमपि पूर्णमेव। दूरदेशात् समागताः सन्ति अस्माकं मध्ये विद्वांसः, वस्तुतः तेषां प्रति हृदयेन कार्तज्ञम् अभिवादनं च व्यनज्मि। तत्र सर्वतः सर्वेषां मूले अस्माकं कुलपतयः सन्ति। तत् तेषां कृपया तेषाम् अनुकम्पया एवं भूताः नैके कार्यक्रमाः अनुष्ठीयन्ते अत्र अस्माकं छात्राणां हिताय, विदुषां मोदाय, ज्ञानवर्धनाय। तत्र सर्वत्रैव अस्माकं कुलपतयः सम्मान्याः आचार्य श्रीनिवास बरखेड़ी महाशयाः
अत्र कारणभूताः सन्ति। अतः भवतां समेषां पक्षतः स्वपक्षतः तेषां कृतेपि सादरं प्रणामाञ्जलिं वच्मि। तत्र समयः नास्ति अधिकः, भवतां कृते उद्बोधनं तत्र शास्त्रीयं व्याख्यानं तत्र भवितव्यमस्ति। अतः अहं तु वस्तुतः दर्शनछात्रः नास्मि, किन्तु अत्यन्तम् आदरेण पश्यामि शास्त्रमिदम्। एवम् अस्मिन् सुअवसरे भवतां समेषां कृते एकवारं विशिष्य छात्राणां कृते साशीर्वादम् अभिनन्दनम् उक्त्वा अतिथीनां विदुषां कृते प्रणामाञ्जलिं समर्प्य विरमामि विस्तरात्। धन्यवादः। धन्यवादाः आचार्याः। भवतां मार्गदर्शने दिनत्रयव्यापिनी इयं संगोष्ठी सुष्ठु प्रवर्तते इत्यहम् आशासे। सम्प्रति वयं कार्यक्रमस्य उद्घाटनसमारोहस्य अन्तिमघट्टे स्मः। सर्वेभ्यः धन्यतां व्याहरन्ति मीमांसा विभागप्राध्यापकाः आचार्याः वेङ्कटेश ताताचार्यवर्याः। नमः सभाभ्यः सभापतिभ्यश्च वो नमः। अस्माकं विश्वविद्यालयस्य कुलपतयः सन्ति आचार्याः श्रीनिवासवर्खेडी महोदयाः। ते तु श्रियः निवासभूताः सन्ति। तेषाम् अस्मिन् विश्वविद्यालये निवासेन नित्यं श्रीः अस्माकं विश्वविद्यालये निवसति। तेषाम् एतादृशं सामर्थ्यमस्ति यत् यावदस्माभिः व्ययीकर्तुं न शक्यते तावत् लभ्यते। अस्माभिः इतः पूर्वं कस्यचित् महतः अपि कार्यक्रमस्य कृते मितं धनं पृच्छ्यते चेदपि कथञ्चित् लभ्यते स्म, न वा लभ्यते स्म। इदानीं लब्धं धनं प्रेषयित्वा कार्यक्रमं कुर्वन्तु। एतन् मार्च् मासाभ्यन्तरे 10 लक्षपरिमितं धनं प्रेषयित्वा अनेन केन्द्रेण कार्यक्रमाः सञ्चालनीयाः, तदर्थं प्रस्तावः प्रेष्यताम् इति आदेशः दत्तः। तर्हि अस्माभिः किं कर्तुं शक्यते इति विचिन्त्य द्वेधा विभागं कृत्वा एकः कार्यक्रमः यथा आचार्यैः होळ्ळमहोदयैः निरूपितम्, एका कार्यशाला छात्राणाम् उपयोगाय, एका विद्वद्गोष्ठी छात्राणां विदुषाञ्च उपयोगाय भवतु इति एवं परिकल्पितमस्ति। तत्र कारणभूताः ये अस्माकं कुलपतयः समर्थाः उदाराः विनियोगपटवश्च, तादृशेभ्यः श्रीनिवासवर्खेडी महोदयेभ्यः धन्यवादान् व्याहरामि। एवम् अस्माकं निदेशकाः ज्योतिर्विदः ग्रहनक्षत्राद्युपासकाः येषां सान्निध्यमात्रेण अस्माकं सर्वे कार्यक्रमाः निर्विघ्नं सुचारु सम्पद्यन्ते, तेषां निदेशकानाम् आचार्याणां हंसधर झा महोदयानाम् अहं प्रणामपूर्वकं कृतज्ञतां निवेदयामि। आचार्यान् कार्यक्रमस्य समन्वयकान् होळ्ळमहोदयान् प्रार्थये तेभ्यः फलप्रदानेन धन्यताम् आविष्कुर्वन्तु इति। एवं येषां वचनं मितं हितं प्रभावकारी च भवति तादृशाः अस्माकं अस्य कार्यक्रमस्य समन्वयकाः भारतीयदर्शनाध्ययनानुसन्धानकेन्द्रस्य समन्वयकाः नवीन होळ्ळमहोदयाः, तेषामपि अहं हृत्पूर्वकं प्रणामपूर्वकं धन्यवादम् आविष्करोमि। आचार्यान् गणेशेश्वरभट्टान् सम्प्रार्थये यत् तेभ्यः फलप्रदानेन धन्यताम् आविष्कुर्वन्तु इति। अस्य कार्यक्रमस्य के उद्घाटकाः भवेयुः इति अस्माभिः विचिन्तिते
अस्माकमेव अङ्गभूतस्य विश्वविद्यालयस्य अङ्गभूतस्य सदाशिवपरिसरस्य छात्राः तत्रैव अध्यापकाः अपि आसन् ये अस्माकं महापात्रमहोदयः विष्णुपदमहापात्रमहोदयाः इदानीं देहल्यां लाल् बहादुर शास्त्री राष्ट्रीयसंस्कृतविश्वविद्यालयस्य न्यायविभागाध्यक्षत्वेन विराजन्ते। ते अत्यन्तं विद्वांसः अपि विद्याफलत्वेन प्राप्तं विनयम् अत्र प्रदर्शितवन्तः। एवम् अग्रे च उद्बोधनं करिष्यन्ति। अग्रिमम् उद्बोधनं दीर्घं भविष्यति इति अत्र साररूपेण अस्याः विद्वद्गोष्ठ्याः विषयान् उपस्थापितवन्तः। तादृशेभ्यः महापात्रवर्येभ्यः अपि प्रणामपूर्वकं कृतज्ञतां समर्पयामि। अहम् अस्माकं परिसरस्य निदेशकान् सम्प्रार्थये फलं प्रदाय तेषां कृतज्ञतां व्याहरन्तु इति। एवं बहुभिः प्रकारैः अस्माकं परिसरेण शृङ्गेरीक्षेत्रेण च सम्बद्धौ अन्वर्थनामानौ द्वौ विद्वांसौ सन्दीपमहोदयौ अस्माभिः प्राप्तौ। एते च विद्वांसः विद्वद्गोष्ठीम् इमां स्वकीयव्याख्यानेन सन्दीपयिष्यन्ति। तस्मात् एतयोरपि अहं धन्यताम् आविष्करोमि। एतयोः सम्माननं पश्चात् भविष्यति व्याख्यानानन्तरम्। एवं अस्य कार्यक्रमस्य उद्घाटनकार्यक्रमस्य सञ्चालकाः अस्माकं परिसरस्य सञ्चालकेषु कार्यक्रमसञ्चालकेषु निपुणतमाः के इति चिन्त्यमाने इमे एव भवन्ति इति झटित्येव सर्वे वयं जानीमः। परिसरस्य सर्वेपि वयं सदस्याः जानीमः। एतेषां यत् सञ्चालनं भवति अत्यन्तं रोचकं भवति। एतेषां सञ्चालनमित्येव न, वार्तापि तादृशी एव भवति। श्लेषपदघटितान्येव वाक्यानि एतैः प्रयुज्यन्ते। सर्वदा हास्यरसं वितरन्तः एव भवन्ति। तादृशाः अस्माकं गणेशभट्टाः सञ्चालकाः सन्ति। तेषामपि अहं कृतज्ञतां निवेदयामि। आचार्यान् नवीनहोळ्ळमहोदयान् सम्प्रार्थये तेभ्यः फलं प्रदाय धन्यताम् आविष्कुर्वन्तु इति। एवं अस्माकं परिसरस्य नानाविभागीयाः प्राध्यापकाः अत्र समुपस्थिताः सन्ति। एवम् अस्य कार्यक्रमस्य संयोजने महान्तं परिश्रमं कृतवन्तः अस्माकं दर्शनविभागीयाः प्राध्यापकाः विशिष्य भवन्ति। तेषामपि अहं कृतज्ञतां निवेदयामि। एवं ये छात्राः अत्र समुपस्थिताः दर्शनविभागीयाः छात्राः विविधैः प्रकारैः यैः अत्र उपकारः कृतः तेषां सर्वेषामपि अहं धन्यवादं निवेदयामि। एवम् अत्र अस्माकं सङ्गणकाध्यापकाः रवीश् महोदयाः एवं संयुक्ता महोदया तयोः अपि तान्त्रिकसहायिका संयुक्ता महोदया ताभ्यामपि अहं कृतज्ञतां निवेद्य विस्तरात् विरमामि। धन्यवादाः। धन्यवादाः आचार्यः वेङ्कटेशताताचार्यवर्याः। भवन्तस्तु मीमांसकाः। मीमांसकाः अर्थवादकुशलाः भवन्ति। स्तुतिनिन्दा अन्यतर वाक्येषु निन्दापरं वाक्यं परित्यज्य भवन्तः सर्वत्र गुणानेव पश्यन्ति, स्तुतिञ्च कुर्वन्ति। इदानीं धन्यवादञ्च अत्र सभायां व्याहृतवन्तः सन्ति। भवद्भ्योऽपि धन्यवादान् समर्पयामि। परिसरस्य निदेशकान् आचार्यान् हंसधर झावर्यान् प्रार्थये वेङ्कटेशताताचार्यवर्येभ्यः फलं प्रदाय तान् सन्तोषयन्तु इति। पुनरेकवारम् उद्घाटनसमारोहे समवेतेभ्यः सर्वेभ्यः विद्वद्भ्यः विद्यार्थिभ्यश्च धन्यवादाः। इदानीम् उद्घाटनसमारोहः अत्रैव समाप्तिमेति। अचिरात् 15 निमेषानन्तरम् अस्याः संगोष्ठ्याः सत्राणि आरभ्यन्ते, यत्र आचार्याणां विष्णुपदमहाभागानाम् एवं
द्वयोः सन्दीपयोः सन्दीपभूतयोः अपि व्याख्यानं भविष्यति। सर्वे वयं तच्छृणुमः। इदानीं लघु विरामं स्वीकुर्मः। ऐक्य शान्तिमन्त्रेण सह सभामिमां समापयामः। ये भवन्तु सुखिनः सर्वे सन्तु निरामयाः पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। शान्तिः शान्तिः।